ಶ್ರೀ ನಾರಾಯಣ ಹೃದಯ ಸ್ತೋತ್ರಂ. ಶ್ರೀ ನಾರಾಯಣ ಹೃದಯ ಸ್ತೋತ್ರ ಜೊತೆ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಹೃದಯ ಸ್ತೋತ್ರನೂ ಓದಲೇಬೇಕು. ಶ್ರೀ ನಾರಾಯಣ ಹೃದಯ ಸ್ತೋತ್ರ. ಅಸ್ಯ ಶ್ರೀ ನಾರಾಯಣ ಹೃದಯ ಸ್ತೋತ್ರ ಮಂತ್ರಸ್ಯ ಭಾರ್ಗವ ಋಷಿಃ, ಅನುಷ್ಠುಪ್ ಛಂದಃ, ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣೋ ದೇವತಾ, ಓಂ ಬೀಜಂ, ನಮಃ ಶಕ್ತಿಃ, ನಾರಾಯಣಾಯೇತಿ ಕೀಲಕಂ, ಶ್ರೀ ಲಕ್ಷ್ಮೀನಾರಾಯಣ ಪ್ರೀತ್ಯರ್ಥೇ ಜಪೇ ವಿನಿಯೋಗಃ. ಕರನ್ಯಾಸಃ. ಓಂ ನಾರಾಯಣಃ ಪರಂ ಜ್ಯೋತಿರಿತಿ ಅಂಗುಷ್ಟಾಭ್ಯಾಂ ನಮಃ. ನಾರಾಯಣಃ ಪರಂ ಬ್ರಹ್ಮೇತಿ ತರ್ಜನೀಭ್ಯಾಂ ನಮಃ. ನಾರಾಯಣಃ ಪರೋ ದೇವ ಇತಿ ಮಧ್ಯಮಾಭ್ಯಾಂ ನಮಃ. ನಾರಾಯಣಃ ಪರಂ ಧಾಮೇತಿ ಅನಾಮಿಕಾಭ್ಯಾಂ ನಮಃ. ನಾರಾಯಣಃ ಪರೋ ಧರ್ಮ ಇತಿ ಕನಿಷ್ಠಿಕಾಭ್ಯಾಂ ನಮಃ. ವಿಶ್ವಂ ನಾರಾಯಣ ಇತಿ ಕರತಲಕರಪೃಷ್ಠಾಭ್ಯಾಂ ನಮಃ. ಅಂಗನ್ಯಾಸಃ. ನಾರಾಯಣಃ ಪರಂ ಜ್ಯೋತಿರಿತಿ ಹೃದಯಾಯ ನಮಃ. ನಾರಾಯಣಃ ಪರಬ್ರಹ್ಮೇತಿ ಶಿರಸೆ ಸ್ವಾಹಾ. ನಾರಾಯಣಃ ಪರೋ ದೇವ ಇತಿ ಶಿಖಾಯೈ ವೌಷಟ್. ನಾರಾಯಣಃ ಪರಂ ಧಾಮೇತಿ ಕವಚಾಯ ಹುಂ. ನಾರಾಯಣಃ ಪರೋ ಧರ್ಮ ಇತಿ ನೇತ್ರಾಭ್ಯಾಂ ವೌಷಟ್. ವಿಶ್ವಂ ನಾರಾಯಣ ಇತಿ ಅಸ್ತ್ರಾಯ ಫಟ್. ದಿಗ್ಬಂಧಃ. ಓಂ ಐಂದ್ರ್ಯಾದಿದಶದಿಶಂ ಓಂ ನಮಃ ಸುದರ್ಶನಾಯ ಸಹಸ್ರಾಯ ಹುಂ ಫಟ್ ಬಧ್ನಾಮಿ ನಮಶ್ಚಕ್ರಾಯ ಸ್ವಾಹಾ ಇತಿ ಪ್ರತಿದಿಶಂ ಯೋಜ್ಯಂ. ಅಥ ಧ್ಯಾನಂ. ಉದ್ಯಾದಾದಿತ್ಯಸಂಕಾಶಂ ಪೀತವಾಸಂ ಚತುರ್ಭುಜಂ ಶಂಖಚಕ್ರಗದಾಪಾಣಿಂ ಧ್ಯಾಯೇರ್ಲಕ್ಷ್ಮೀಪತಿಂ ಹರಿಂ. ತ್ರೈಲೋಕ್ಯಾಧಾರಚಕ್ರಂ ತದುಪರಿ ಕಮಠಂ ತತ್ರ ಚಾನಂತಭೋಗೀ ತನ್ಮಧ್ಯೆ ಭೂಮಿಪದ್ಮಾಂಕುಶಶಿಖರದಳಂ ಕರ್ಣಿಕಾಭೂತಮೇರುಂ. ತತ್ರಸ್ಥಂ ಶಾಂತಮೂರ್ತಿಂ ಮಣಿಮಯಮಕುಟಂ ಕುಂಡಲೋದ್ಭಾಸಿತಾಂಗಂ ಲಕ್ಷ್ಮೀನಾರಾಯಣಾಖ್ಯಂ ಸರಸಿಜನಯನಂ ಸಂತತಂ ಚಿಂತಯಾಮಿ. ಅಥ ಮೂಲಾಷ್ಟಕಂ. ಓಂ ನಾರಾಯಣಃ ಪರಂ ಜ್ಯೋತಿರಾತ್ಮಾ ನಾರಾಯಣಃ ಪರಃ ನಾರಾಯಣಃ ಪರಂ ಬ್ರಹ್ಮ ನಾರಾಯಣ ನಮೋಸ್ತುತೇ. ನಾರಾಯಣಃ ಪರೋ ದೇವೋ ಧಾತಾ ನಾರಾಯಣಃ ಪರಃ ನಾರಾಯಣಃ ಪರೋ ಧಾತಾ ನಾರಾಯಣ ನಮೋಸ್ತುತೇ. ನಾರಾಯಣ ಪರಂ ಧಾಮ ಧ್ಯಾನಂ ನಾರಾಯಣಃ ಪರಃ ನಾರಾಯಣ ಪರೋ ಧರ್ಮೋ ನಾರಾಯಣ ನಮೋಸ್ತುತೇ. ನಾರಾಯಣಃ ಪರೋ ವೇದ್ಯಃ ವಿದ್ಯಾನಾರಾಯಣಃ ಪರಃ ವಿಶ್ವಂ ನಾರಾಯಣಃ ಸಾಕ್ಷಾನ್ನಾರಾಯಣ ನಮೋಸ್ತುತೇ. ನಾರಾಯಣಾದ್ವಿಧಿರ್ಜಾತೋ ಜಾತೋ ನಾರಾಯಣಾದ್ಭವಃ ಜಾತೋ ನಾರಾಯಣಾದಿಂದ್ರೋ ನಾರಾಯಣ ನಮೋಸ್ತುತೇ. ರವಿರ್ನಾರಾಯಣಸ್ತೇಜಃ ಚಂದ್ರೋ ನಾರಾಯಣೋ ಮಹಾ ವಹ್ನಿರ್ನಾರಾಯಣಃ ಸಾಕ್ಷಾನ್ನಾರಾಯಣ ನಮೋಸ್ತುತೇ. नारायण उपास्य स्याद्गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। नारायणः फलं मुख्यं सिद्धिर्नारायणः सुखं। सेव्यो नारायणः शुद्धो नारायण नमोऽस्तु ते। अथ प्रार्थनादशकम्। नारायण त्वमेवासीदहराख्ये हृदि स्थितः। प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः। त्वदाज्ञां शिरसा धृत्वा जपामि जनपावनम्। नानोपासनमार्गाणां भवकृद्भावबोधकः। भवार्तकृद्भवातीतो भवसौख्यप्रदो मम। त्वन्मायामोहितं विश्वं त्वयैव परिकल्पितम्। त्वदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी। त्वमेताञ्च पुरस्कृत्य सर्वकामान् प्रदर्शय। न मे त्वदन्यस्त्रातास्ति त्वदन्यन्न हि दैवतम्। त्वदन्यं न हि जानामि पालकं पुण्यवर्धनम्। यावत् सांसारिको भावो मनस्थो भावनात्मकः। तावत् सिद्धिर्भवेत् साध्या सर्वथा सर्वदा विभो। पापिनामहमे व्याघ्रो दयाळूनां त्वमग्रणिः। दयानीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये। त्वयाहं नैव सृष्टश्चेन्न स्यात्तव दयाळुता। आमयो वा न सृष्टश्चेदौषधस्य वृतोदयः। पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृत्। त्वदन्यः कोऽत्र पापैभ्यस्त्रातास्ति जगतीतले। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव सेव्यश्च गुरुस्त्वमेव, त्वमेव सर्वं मम देव देव। प्रार्थनादशकं चैव मूलाष्टकमतः परम्। यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मीः स्थिरा भवेत्। नारायणस्य हृदयं सर्वाभीष्टफलप्रदं। लक्ष्मीः हृदयकं स्तोत्रं यदि चेत्तद्विना कृतं। तत्सर्वं निष्फलं प्रोक्तं लक्ष्मीः क्रुध्यति सर्वदा। एतत् सङ्कलितं स्तोत्रं सर्वकामफलप्रदं। लक्ष्मीः हृदयकं चैव तथा नारायणात्मकं। जपेद्यः सङ्कलीकृत्य सर्वाभीष्टमवाप्नुयात्। नारायणस्य हृदयामादौ जप्त्वा ततः परम्। लक्ष्मीः हृदयकं स्तोत्रं जपेन्नारायणं पुनः। पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत्। पुनर्नारायणं जाप्यं सङ्कलीकरणं भवेत्। एवं मध्ये द्विवारेण जपेत् सङ्कलितं तु तत्। लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितम्। तद्वज्जपादिकं कुर्यादेतत् सङ्कलितं शुभम्। सर्वान् कामान्मवाप्नोति आधिव्याधिभयं हरेत्। गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत्। इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा। तस्मात् सर्वप्रयत्नेन गोपयोत्साधयो सुधीः। यत्रैतत् पुस्तकं तिष्ठेर्लक्ष्मीर्नारायणात्मकम्। भूतपैशाचवेताळा भयं नैव तु सर्वदा। लक्ष्मीः हृदयकं प्रोक्तं विधिना साधयोत्सुधिः। भृगुवारे च रात्रौ च पूजायेत् पुस्तकद्वयम्। सर्वथा सर्वदा सत्यं गोपयोत्साधयोत्स्तुतिः। गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः। इथर्वरहस्ये उत्तरभागे नारायणहृदयं ಸಂಪೂರ್ಣಂ. ನಾರಾಯಣ ಹೃದಯ ಜೊತೆ ಶ್ರೀ ಲಕ್ಷ್ಮೀ ಹೃದಯ ಸ್ತೋತ್ರನು ಓದಲೇಬೇಕು. ಲಕ್ಷ್ಮೀ ಹೃದಯ ಸ್ತೋತ್ರ ಲಿಂಕ್ ಡಿಸ್ಕ್ರಿಪ್ಷನಲ್ಲಿ ಇದೆ.